ॐ श्री परमात्मने नमः। अथ षोडशोऽध्यायः दैवासुरसम्पद्विभागयोगः। श्री भगवानुवाच, अभयं सत्त्वसंशुद्धिः ज्ञानयोगव्यवस्थितिः दानन्दमश्च यज्ञश्च स्वाध्यायास्तप आर्जवम्। अहिंसा सर्वमक्रोधः यागः शान्तिरुपैशुनम् दयाभूतेष्वलोलुप्त्वम् मार्दवम् हीरचापलम् तेजःक्षमाधृतिश्चौचम् अद्रोः नातिमानिता। भवन्ति सम्पदं दैवीम् अभिजातस्य भारत। दम्भो दर्पोऽभिमानश्च क्रोधः पारुष्यमेव च। अज्ञानं चाभिजातस्य पार्थ सम्पदमासुरी। दैवी सम्पद्विमोक्षाय निबन्धायासुरीमता। माशु च सम्पदं दैवीम् अभिजातोऽसि पाण्डव। द्वौ भूतसर्गो लोकेऽस्मिन् दैव आसुर एव च। दैवो विस्तरशमेषणो प्रवृत्तिं च निवृत्तिं च जनानविदुरासुराः। न शौचन्नापि चाचारः न सत्यन्तेषु विद्यते। असत्यमप्रतिष्ठन्ते जगदाहुरनीश्वरम्। अपरस्परसम्भूतम् किमन्यत् कामहैतुकम्। एतान् दृष्टिमवष्टभ्य नष्टात्मानोऽल्पबुद्धयः। प्रभवन् जगतो हिताः काममाश्रित्य दुष्पूरम् दम्भमानमदान्विताः। मोहाद्गृहीत्वा सद्राहान् प्रवर्तन्ते शुचिव्रताः। चिन्तामपरिमेयाञ्च प्रलयान्तामुपाश्रिताः। कामोपभोगपरमाः एतावदिति निश्चिताः। आशापाशशतैर्बद्धाः कामक्रोधपरायणाः। ईहन्ते कामभोगार्थम् अन्यायेनार्थ सञ्चयान्। इदमद्य मया लब्धम् इमं प्राप्स्ये मनोरथम्। इदमस्तीदमपि मे भविष्यति पुनर्धनम्। असौ मया हतः शत्रुः हनिष्ये चापरानपि। ईश्वरोऽहमहं भोगी सिद्धोऽहं बलवान् सुखी। आढ्योऽभिजनवानस्मि कोऽन्योऽस्ति सदृशो मया। यक्ष्ये दास्यामि मोदिष्ये इत्यज्ञानविमोहिताः। अनेकचित्ता विभ्रान्ता मोहजालसमावृताः। प्रसक्ताः कामभोगेषु पतन्ति नरकेषु च। आत्मसम्भाविता स्तब्धाः धनमानमदान्विताः। यजन्ते नाम यज्ञैस्ते दम्भेनाविधिपूर्वकम्। अहङ्कारं बलं दर्पं कामं क्रोधं च संश्रिताः। मामात्मपरदेहेषु प्रद्विषन्तोऽभ्यसूयकाः। तानहं द्विषतः क्रूरान्
संसारेषु नराधमान् क्षिपाम्यजश्रमशुभान् आसुरीष्वेव योनिषु आसुरीं योनिमापन्नाः मूढा जन्मनि जन्मनि मामप्राप्यैव कौन्तेय तथो यान्त्यदमां गतिम् त्रिविधं नरकस्येदं द्वारं नाशनमात्मनः कामः क्रोधस्तथा लोभः तस्मादेतत्त्रयं त्यजेत् एतैर्विमुक्तः कौन्तेय तमो द्वारे स्त्रिभिर्नरः आचार्यत्मात्मनः श्रेयः ततो याति परां गतिम् यश्चास्त्रविधिमुत्सृज्य वर्तते कामकारतः न स सिद्धिमवाप्नोति न सुखं न परां गतिम् तस्माच्छास्त्रं प्रमाणन्ते कार्याकारव्यवस्थितौ ज्ञात्वा शास्त्रविधानोक्तं कर्म कर्तुमिहारसि ॐ तत्सद्दिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे दैवासुरसम्पद्विभागयोगो नाम षोडशोऽध्यायः ॐ श्रीकृष्ण